हाँ, तो एक एक मिनट, रिकॉर्डिंग शुरू कर दिया, बाद में बोलता हूँ मैं। चलो। ओके। हरे कृष्णा। Govind Ashtakam by Adi Shankaracharya that we are learning. Today we will learn the second shloka. We have already learnt it in the prose mode and we will now directly learn in the tune. मृत्स्नामसीहेति यशोदा मृत्स्नामसीहेति यशोदा मृत्स्नामसीहेति यशोदा मृत्स्नामसीहेति यशोदा ताडन शैशव सन्त्रासम् ताडन शैशव सन्त्रासम् व्याधितवक्त्रालोकितलोकाल व्याधितवक्त्रालोकितलोक लो। ये कैसा ब्रेक करना है, I am not very sure. लोक चतुर्दश लोकालिम it should be Aloka, okay? Loka Aloka Aloka Chaturdasha Lokalim Aloka Chaturdash Lokalim Lokatraya Puramulastambham Lokatraya Puramulastambham Lokalokamanalokam Lokalokamanalokam Lokesham Paramesham Pranamat Lokesham Pranamat Lokesham Paramesham Pranamat Lokesham Pranamat Govindam Paramanandam Govindam Paramanandam Govindam Paramanandam Govindam Paramanandam. Now we will learn line by line. Mritsnamadsi Yashoda ताडन शैशव सन्त्रासम् मृत्स्नामसीहेति यशोदा ताडन शैशव सन्त्रासम् मृत्स्नामत्सीहेति यशोदा ताडन शैशव सन्त्रासम् मृत्स्नामसीहेति यशोदा ताडन शैशव सन्त्रासम् व्याधितवक्त्रालोकितलोक आलोक चतुर्दश लोकालिम् आलोक चतुर्दश लोकालिम् व्याधितवक्त्रालोकितलोक आलोक चतुर्दश लोकालिम् लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकम् लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकम्। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकम्। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकम्। लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। लोकेशं प्रणमत गोविन्दं परमानन्दम्। दो लाइन। मृत्स्नामसीहेति यशोदा तादन शैशवसन्त्रासं व्याधितवक्त्रालोकितलोक लोक आलोक चतुर्दश लोकालिम्। मृत्स्नामसि वेरी सॉरी। मृत्स्नामसीहेति यशोदा ताडन शैशवसन्त्रासं व्याधितवक्त्रालोकितलोक आलोक चतुर्दश लोकालिम्। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। लोकत्रयपुरमूलस्तम्भं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं प्रणमत गोविन्दं परमानन्दम्। अब ध्यान से सुनो पूरा श्लोक। मृत्स्नामत्सीहेति यशोदा ताडन शैशवसन्त्रासं व्याधितवक्त्रालोकितलोक आलोक चतुर्दश लोकालिं। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। यशोदा शैशवसन्त्रासं लोकालोकचतुर्दशलोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं प्रणमत गोविन्दं परमानन्दम्। मृत्स्नामसीहेति यशोदा ताडन शैशव सन्त्रासं व्याधितवक्त्रालोकितलोक आलोक चतुर्दश लोकालिं। लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्। लोकेशं गोविन्दं परमानन्दम्. Let us go to the next verse, verse number 3. Iska individual words let us learn first. Traivishtapa Ripu Veera Ghnam Kshiti Bhara Ghnam GHNAM. Okay. Ghnam Kai Bhava Roga फिर से घ्नम कैवल्यम नवनीत हारम अनाहारम भुवन आहारम वैमल्य स्फुट चेतः वृत्ति विशेष आभास मनाभासम शैवं केवल शांतं प्रणमत गोविंदं परमानंदं. Let us see the translation. Govinda is the destroyer of the enemies of the gods, the remover of earth's burden, and the healer of the disease of worldly existence. He is the embodiment of liberation, enjoys butter, yet is self-sustained and the sustainer of the universe. His pure consciousness shines without any distortion, but bow down to Govinda, the supreme bliss. Let us learn line by line. Traivishtapa Ripu Viragnam Each line itself is divided into two parts, and we will learn like that accordingly. Traivishtapa Ripu Viragnam. माता जी थोड़ा सा फॉन्ट बढ़ा सकते हैं because font प्रभु जी बाहर जाएगा। आपके इधर देखो जरा प्लीज। हाँ, हो गया। Thank you. क्षितिभरग्नम भव रोगग्नम। क्षितिभारग्नम भवरोगग्नम। क्षितिभारग्नम भवरोगाग्नम। Rogagnam. Okay. Kaivalyam Navanitaharam. Kaivalyam Navanitaharam. Kaivalyam Navneetaharam. Anaharam Bhuvanaharam. Anaharam Bhuvanaharam. Vaimalya Sfuta Cheto Vritti. Vaimalya Sfuta Cheto Vritti. Visheshabhasa Manabhasam. Visheshabhasa Manabhasam. किसको ये टफ जा रहा है तो they can break that also. Vishesha Abhasa मनाभासम। Vishesha Abhasa Manabhasam. शैवं केवल शांतं प्रणमत। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दं। शैवं केवल शांतं प्रणमत। शैवं केवल शान्तं प्रणमत। गोविन्दं परमानन्दं। गोविन्दं परमानन्दं। गोविन्दं परमानन्दं। गोविन्दं परमानन्दं। अभी लाइन बाय लाइन करेंगे। त्रैविष्टप रिपु वीरग्नं क्षितिभारग्नं भवरोगाग्नं। One more time. त्रैविष्टपरिपु वीरग्नं क्षितिभारग्नं भवरोगग्नं। त्रैविष्टपरिपुवीरग्नं। Second line. कैवल्यं नवनीतहारम् अनाहारं भुवनाकारम्। कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। कैवल्यं नवनीतहारम् अनाहारं भुवनाकारम्। कैवल्यं नवनीताहारम् भुवनाहारम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासमनाभासम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासम् अनाभासम्। वैमल्यस्फुटचेतो विशेषाभासम्। ये मनाभासम पढ़ा था वो गलत है। विशेषाभासम अनाभासम। ओके। शैवं केवल शांतं प्रणमत गोविंदं परमानंदम। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। शैवं केवल शांतं प्रणमत गोविंदं परमानंदम। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। दो दो लाइन। त्रैविष्टपरिपु वीरग्नं क्षितिभारग्नं भवरोगाग्नं कैवल्यं नवनीतहारम् अनाहारं भुवनाहारम्। त्रैविष्टपरिपुवीरग्नं भवरोगग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। One more time. Traivishtaparipu Viragnam Kshitibharagnam Bhavarogagnam Kaivalyam Navanitaharam Anaharam Bhuvanaharam. त्रैविष्टपरिपुवीरग्नं भवरोगग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। Vaimalya Sfuta Cheto Vritti Visheshabhasa Manabhasam Shaivam Kevala Shantam Pranameta Govindam Paramanandam. विशेषाभासम् Govindam Parama. One more time. Vaimalya Sfuta Cheto Vritti Visheshabhasa Manabhasam Shaivam Kevala Shantam Pranamata Govindam Pranamam Paramanandam. Govindam Paramanandam. Pura shlok. Traivishtaparipu Viragnam Kshitibharagnam Kshitibharagnam Bhava Rogagnam Kaivalyam Navanitaharam Anaharam Bhuvanaharam Vaimalyasfuta Cheto Vritti Visheshabhasha Manabhasam Shaivam Kevala Shantam Pranamata Govindam Paramanandam. Pura shlok, one more time. Traivishtaparipu Viragnam Kshitibharagnam Bhava Rogagnam Kaivalyam Navanitaharam Anaharam Bhuvanaharam Vaimalyasfuta Cheto Vritti Visheshabhasa Manabhasam Shaiva Kevala Shantam Pranamata Govindam Paramanandam. Vishtaparipuviragam Kshitibharam Kaivalyam Navanitaharam Bhuvanaharam Visheshabhasa Manabhasam Shaivam Kevala Shantam Pranamata Govindam Paramanandam. Let us learn the shloka line by line. Traivishtaparipuviragam Traivishtaparipuviragam Kshitibharagnam Bhavarogagnam Kshitibharagnam Bhavarogagnam Kaivalyam Navanitaharam Kaivalyam नवनीताहारम्। अनाहारं भुवनाहारम्। अनाहारं भुवनाहारम्। वैमल्यस्फुटचेतो वृत्ति। वैमल्यस्फुटचेतो वृत्ति। विशेषाभासमनाभासम्। विशेषाभासमनाभासम्। वन लाइन चल रहा है क्या हाफ हाफ? शैवं केवल शांतं प्रणमत। शैवं केवल शांतं प्रणमत। गोविंदं परमानंदम्। गोविंदं परमानंदम्। अभी लाइन बाय लाइन करेंगे। त्रैविष्टपरिपुवीरग्नं क्षितिभरग्नं क्षितिभारग्नं भवरोगाग्नं। त्रैविष्टपरिपुवीरग्नं क्षितिभारग्नं भवरोगाग्नं। परिपूरीरत्नं क्षितिभारग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासमनाभासम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासमनाभासम्। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। दो दो लाइन एक साथ। त्रैविष्टपरिपुवीरग्नं क्षितिभारग्नं भवरोगाग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। परिभारज्ञं त्रैवेष्टपरिपुवीरग्नं क्षितिभारग्नं भवरोगाग्नं कैवल्यं नवनीताहारं अनाहारं भुवनाहारम्। वैमल्यस्फुटचेतो वृत्तिविशेषाभास विशेषाभासम् अनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासम् अनाभासं शैवं केवल शान्तं प्रणमत गोविन्दं परमानन्दम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासमनाभासं शैवं केवलं प्रणमत गोविन्दं परमानन्दम्। पूरा श्लोक। त्रैविष्टपरिपुवीरग्नं क्षितिभारग्नं भवरोगाग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासम् अनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम्। विशेषाभासम् अनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम्। One more time, listen and chant nicely. त्रैविष्टपरिपुवीरग्नं क्षितिभारग्नं भवरोगाग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारम्। वैमल्यस्फुटचेतो वृत्ति विशेषाभासम् अनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम्। आज सीखा हुआ दूसरा और तीसरा श्लोक एक बार मेरे से पारायण होगा, ध्यान से सुनना। मृत्स्नामसीहेति यशोदा ताडन शैशवसन्त्रासं व्याधितवक्त्रालोकितलोक आलोकचतुर्दशलोकालिं लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम्. Verse number 3. त्रैविष्टपरिपुवीरग्नं क्षितिभरणं क्षितिभराग्नं भवरोगग्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारं वैमल्यस्फुटचेतो वृत्ति विशेषाभासम् अनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम्. All of you repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna Hare Hare, Krishna Krishna Hare Hare, Hare Rama Hare Rama, Hare Rama Hare Rama, Rama Rama Hare Hare.